ॐ अथ त्रयोदशोऽध्यायः। अथ त्रयोदशोऽध्यायः। क्षेत्रक्षेत्रज्ञविभागयोगः। क्षेत्रक्षेत्रज्ञविभागयोगः। श्रीभगवानुवाच श्रीभगवानुवाच इदं शरीरं कौन्तेय इदं शरीरं कौन्तेय इदं शरीरं कौन्तेय इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते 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 एतद्यो वेत्ति तं प्राहुः एतद्यो वेत्ति तं प्राहुः एतद्यो वेत्ति तं प्राहुः एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञं चापि मां विद्धि क्षेत्रज्ञं चापि मां विद्धि क्षेत्रज्ञं चापि मां विद्धि क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत सर्वक्षेत्रेषु भारत सर्वक्षेत्रेषु भारत सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानम् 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 यत्तज्ज्ञानं मतं मम यत्तज्ज्ञानं मतं मम यत्तज्ज्ञानं मतं मम यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् तत्क्षेत्रं यच्च यादृक् च तत्क्षेत्रं यच्च यादृक् च तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत् यद्विकारि यतश्च यत् यद्विकारि यतश्च यत् यद्विकारि यतश्च यत् स च यो यत्प्रभावश्च स च यो यत्प्रभावश्च स च यो यत्प्रभावश्च स च यो यत्प्रभावश्च तत्समासेन मे शृणु तत्समासेन मे शृणु तत्समासेन मे शृणु तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतम् ऋषिभिर्बहुधा गीतम् ऋषिभिर्बहुधा गीतम् ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक्
छन्दोभिर्विविधैः पृथक् छन्दोभिर्विविधैः पृथक् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव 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 हेतुमद्भिर्विनिश्चितैः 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 महाभूतान्यहङ्कारः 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 बुद्धिरव्यक्तमेव च बुद्धिरव्यक्तमेव च बुद्धिरव्यक्तमेव च बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च इन्द्रियाणि दशैकञ्च इन्द्रियाणि दशैकञ्च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः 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 इच्छाद्वेषः सुखं दुःखम् इच्छाद्वेषः सुखं दुःखम् इच्छाद्वेषः सुखं दुःखम् इच्छाद्वेषः सुखं दुःखम् सङ्घातश्चेतनाधृतिः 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 एतत् क्षेत्रं समासेन एतत् क्षेत्रं समासेन एतत् क्षेत्रं समासेन एतत् क्षेत्रं समासेन सविकारमुदाहृतम् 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 अमानित्वमदम्भित्वम् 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 अहिंसा क्षान्तिरार्जवम् अहिंसा क्षान्तिरार्जवम् अहिंसा क्षान्तिरार्जवम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचम् आचार्योपासनं शौचम् आचार्योपासनं शौचम् आचार्योपासनं शौचम् स्थैर्यमात्मविनिग्रहः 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 इन्द्रियार्थेषु वैराग्यम् इन्द्रियार्थेषु
इन्द्रियार्थेषु वैराग्यम् इन्द्रियार्थेषु वैराग्यम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च अनहङ्कार एव च अनहङ्कार एव च अनहङ्कार एव च जन्म मृत्युजरा व्याधि जन्म मृत्युजरा व्याधि जन्म मृत्युजरा व्याधि जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् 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 असक्तिरनभिष्वङ्गः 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 पुत्रदारगृहादिषु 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 नित्यं च समचित्तत्वम् नित्यं च समचित्तत्वम् नित्यं च समचित्तत्वम् नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु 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 मयि चानन्ययोगेन मयि चानन्ययोगेन मयि चानन्ययोगेन मयि चानन्ययोगेन भक्तिरव्यभिचारिणी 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 विविक्तदेशसेवित्वम् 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 अरतिर्जनसंसदि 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 हरिः ॐ अथ त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञविभागयोगः श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु
ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः इच्छाद्वेषः सुखं दुःखं सङ्घातश्चेतनाधृतिः एतत्क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वमदम्भित्वमहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्ममृत्युजराव्याधिदुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वमिष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वमरतिर्जनसंसदि हरिः ॐ।